నమస్తే ఎన్ఎస్ ఛానల్కు స్వాగతం. శ్రీశైల క్షేత్రంలో నిర్వహించబడుతున్న మహాకుంభాభిషేక కార్యక్రమం శ్రీమద్ శ్రీశైల జగద్గురువుల దివ్య సాన్నిధ్యమున ప్రారంభించబడింది. ఈ రోజు ఆంధ్రప్రదేశ్ దేవాదాయ శాఖ మంత్రి పాల్గొనడం జరిగింది. विशाल नामधेयस्य समान्याः वज्राक्षत्रे जातायाः कीर्ति विशाल नामवत्याः अस्यमानस्य कुमारस्य वज्राक्षत्रे जातस्य वेङ्कट सत्यवीर नामधेयस्य अस्यमानस्य भैरवार गोत्रोद्भवस्य उत्तराक्षत्रे जातस्य श्रीनिवास ओम प्रशांत नामधेयस्य अस्यमान्याः आर्द्राक्षत्रे जातायाः कंचनावत्याः कुमारस्य अनुराधा नक्षत्रे जातस्य नरेन आदित्या नामधेयस्य कृष्णकुमारनामवत्याः नागेन्द्र वेङ्कटनामधेयस्य सह कुटुम्बस्य अस्मिन् लोके समस्त सज्जन।